अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। दर्शनपत्रे एकादशवर्गस्य द्वितीयः पाठः न्यायवैशेषिकदर्शनपरिचयः। तत्र द्वितीयः वर्गः न्यायवैशेषिकदर्शनपरम्परा क्रमप्राप्तः तृतीयो वर्गः, परन्तु अस्य पाठस्य द्वितीयो वर्गः। सर्वप्रथमं न्यायदर्शनस्य पारम्परिकग्रन्थानां परिचयं प्रयच्छति। ततश्च वैशेषिकदर्शने विस्तृतानां ग्रन्थानां च तेषां परिचयं स्थूलरूपेण प्रयच्छति। ग्रन्थपरम्परायाः परिचयः। प्राच्यन्यायग्रन्थेषु गौतमप्रणीतन्यायसूत्रं सर्वप्राचीनमस्ति। प्राचीनन्यायः इत्येवं रूपेण उच्यते चेत् तदानीं वैशेषिकसूत्रमपि भवति, गौतमसूत्रमपि भवति। तत्र गौतमसूत्रं सर्वप्राचीनं भवति। तत्सूत्रं गौतमेन प्रणीतं न्यायसूत्रम् इत्येवं रूपेण प्रसिद्धम्। अस्य ग्रन्थस्योपरि अनेकानि भाष्याणि पूर्वमेव उक्तमपि तदिदानीं पुनः उक्त्वा अग्रे ग्रन्थपरम्परां दर्शयति। अनेकानि भाष्याणि रचितानि आसन्, परन्तु वात्स्यायनस्य न्यायभाष्यं यद्वर्तते तत् सर्वप्राचीनं, प्रधानं, पूर्णम् एवञ्च प्रसिद्धञ्च वर्तते। इदम् इदानीम् अपि उपलभ्यते। नाम वात्स्यायनभाष्यं यद्वर्तते तत् इदानीमपि न्यायभाष्यम् उपलभ्यते। योऽयं कामसूत्रस्य कर्ता वात्स्यायनः स एव अस्य न्यायदर्शनस्यापि भाष्यकारः। न्यायभाष्यं विरचितवान्। अस्य भाष्योपरि पूर्वम् उक्तमेव भारद्वाजस्य अस्य भाष्यस्य भारद्वाज उद्योतकराचार्यः न्यायभाष्यस्य वार्तिकं रचितवान्। भारद्वाजाचार्यः उद्योतकारः इत्येवं रूपेण उच्यते। सत्यं उद्योतकराचार्यः न्यायभाष्यवार्तिकं रचितवान्। भारद्वाजमेव उद्योतकराचार्यः इत्येवं रूपेण उपपादयन्ति। तस्यैव भाष्यं तत् वार्तिकं तत् भारद्वाजवृत्तिः इत्येवं रूपेण प्रसिद्धम्। तत्र यत् काव्यं वासवदत्तायाः रचयिता सुबन्धुः स्वकाव्ये उद्योतकारम् उल्लिखितवान्। नाम काव्यग्रन्थे येनम् उद्योतकारं भारद्वाजं, नाम भारद्वाजगोत्रोत्पन्नं, तम् उद्योतकारम् उल्लिखति अग्रे तत्र कुत्रचित्। नाम साहित्यग्रन्थेष्वपि एतस्य उल्लेखः लभ्यते। कस्य? उद्योतकरस्य, उद्योतकराचार्यस्य, कस्य? भारद्वाजस्य, वृत्तिकारस्य इत्यर्थः। वार्तिककारस्य। अतः स्पष्टयति सुबन्धुः वासवदत्ता नाटिकायाः नाटकस्य सः कर्ता, सः एनम् उल्लिखति इत्यर्थः। एवं एतस्य उद्योतकरस्य भारद्वाजस्य यत् खण्डनमपि करोति न्यायबिन्दौ। कः इति चेत् धर्मकीर्तिः। यत् धर्मकीर्तिः सः दिङ्नागस्य सुप्रसिद्धः टीकाकारः। दिङ्नागः इत्येवं रूपेण दिङ्नागः इति कश्चित्
तस्य ग्रन्थः तस्य टीकाकारः अयं कः धर्मकीर्तिः सः ज्ञायते कुत्र सुप्रसिद्धटीका का दिङ्नागस्य ग्रन्थः कः प्रमाणवार्तिकं तस्य व्याख्या न्यायबिन्दुः इति तत्र न्यायबिन्दौ एषः ज्ञायते दिङ्नागस्य यः सुप्रसिद्धः टीकाकारः धर्मकीर्तिः सः उद्योतकारस्य खण्डनमपि कृतवान् कुत्र खण्डनं कृतवान् न्यायबिन्दौ प्रमाणवार्तिके न्यायबिन्दौ च उद्योतकरस्य प्रमाणवार्तिकमपि अस्ति न्यायबिन्दुरपि अस्ति तयोः द्वयोः अपि ग्रन्थयोः एतस्य भारद्वाजवृत्तिकारस्य उद्योतकरस्य खण्डनमपि अकरोत् इत्यर्थः एवञ्च न्यायबिन्दुः इत्येकः ग्रन्थः प्रमाणवार्तिकम् इत्येवं रूपेण ग्रन्थः तत्र एतस्य खण्डनं दृश्यते योऽयं ग्रन्थः दिङ्नागस्य इति धर्मकीर्तिः इति प्रसिद्धस्य एवम् एतत् अपेक्षितं नासीत् किमर्थम् उक्तवान् इति न ज्ञायते मिथिलावास्तव्यः वाचस्पतिमिश्रः उद्योतकारस्य वार्तिकोपरि तात्पर्यटीकां रचितवान् एतदपेक्षितम् एषा उद्योतकारस्य वार्तिकः नाम भारद्वाजवृत्तिः वृत्तेः उपरि तात्पर्यटीकां सः व्यरचयत् कः वाचस्पतिमिश्रः कोऽयं वाचस्पतिमिश्रः सः मिथिलावास्तव्यः मैथिलेयः इत्यर्थः नाम जानक्याः नगरं बिहारप्रान्ते विद्यमानं नेपालप्रान्ते विद्यमानं तस्य नगरस्य ज्ञायते मिथिलायाः वास्तव्यः अयं वाचस्पतिमिश्रः तस्य सः एतदुपरि तात्पर्यटीकां रचितवान् अयं तात्पर्याचार्यः इत्युच्यते वाचस्पतिमिश्रं तात्पर्याचार्यः इत्येवं रूपेणापि प्रसिद्धः वाचस्पतिमिश्रः यतोहि तात्पर्यटीकां व्यरचयत् अतः तात्पर्याचार्यः इत्येवं रूपेण प्रसिद्धः नाम वृत्तिग्रन्थस्य न्यायवार्तिकतात्पर्यम् इत्येवं रूपेण प्रसिद्धिः एते अतः अयं न्यायवार्तिकतात्पर्यटीकां व्यरचयत् अतः न्यायवार्तिकतात्पर्यटीकाकारः अयं वाचस्पतिमिश्रः स च टीकाचार्यः तात्पर्यटीकाचार्यः इत्येवं रूपेण प्रसिद्धः तात्पर्याचार्यः इति प्रसिद्धः एवम् अस्य अपरः ग्रन्थः वाचस्पतिमिश्रस्य कः न्यायसूचीनिबन्धः इत्येवं रूपेणापि वर्तते न्यायवार्तिकतात्पर्यटीकामपि रचितवान् एवञ्च सूचीनिबन्धमपि रचितवान् अयं ग्रन्थकारः सर्वतन्त्रस्वतन्त्रः इति नाम्नापि प्रसिद्धः वाचस्पतिमिश्रः सर्वतन्त्रस्वतन्त्रः न्यायवार्तिकतात्पर्यटीकाकारः एवञ्च न्यायसूचीनिबन्धस्यापि कर्ता दशमशतके करिओन् ग्रामनिवासी उदयनाचार्यः तात्पर्यटीकायाः उपरि तात्पर्यटीकापरिशुद्धिः इत्येवं रूपेण रचनाम् अकरोत् न्यायसूत्रं तस्य कृते भारद्वाजवृत्तिः उद्योतकरवृत्तिः तत्कृते वाचस्पतिमिश्रस्य न्यायवार्तिकतात्पर्यटीका तस्य उपरि तात्पर्यटीकापरिशुद्धिः इति उदयनाचार्यः ग्रन्थं व्यरचयत् उदयनाचार्यस्य अपरोपि ग्रन्थः अस्ति न्यायकुसुमाञ्जलिः इति तदपि अग्रे उपादेश्यते न्यायवार्तिकतात्पर्यटीका न्यायवार्तिकतात्पर्यटीकापरिशुद्धिः तात्पर्यटीका तु वाचस्पतिमिश्रस्य योऽयं सर्वतन्त्रस्वतन्त्रः इत्येवं रूपेण प्रसिद्धः न्यायसूचीनिबन्धस्य कर्ता अपि स एव न्यायवार्तिकतात्पर्यटीकापरिशुद्धिः इत्येवं रूपेण एकां व्याख्याम् उदयनाचार्यः व्यलिखत्
नाम तात्पर्यटीकायां दोषो वर्तते, तत् टीकायां विद्यमानदोषाणां परिशुद्धिः, तस्य परिष्कारः अस्ति, तत् परिष्कारे दोषो वर्तते इति तत् दोषम् उद्भाव्य प्रदर्श्य तस्य परिशोधनमपि कृत्वा एषः ग्रन्थं विरचितवान् इत्यर्थः। सः उदयनाचार्यः कविवोन् ग्रामनिवासी, तदपि प्रायः तत्रैव नेपालप्रान्ते एव वर्तते इति मन्ये। एतदतिरिच्य न्यायकुसुमाञ्जलिः, न्यायकुसुमाञ्जलिः अपि तस्यैव, कस्य? उदयनाचार्यस्य। नाम टीकापरिशुद्धिमपि विरचय्य अनन्तरं एषः एतद्विना एतदपि लिखितवान्, आत्मतत्त्वविवेकः एवं न्यायकुसुमाञ्जलिः इति। न्यायकुसुमाञ्जलिः इत्येवं रूपेण एकं ग्रन्थं विलिख्य तत्र पूर्णरूपेण कारिकारूपेण न्यायतत्त्वादिकं निखिलमपि प्रतिपाद्य ईश्वरतत्त्वं विवेचयति विशिष्टरूपेण। एवञ्च आत्मतत्त्वविवेकः इति आत्मतत्त्वविषये एव एकः ग्रन्थः, वादग्रन्थः, प्रौढग्रन्थः, तदपि सः विरचितवान्। कः? उदयनाचार्यः। एतद्ग्रन्थद्वयमपि तेन उदयनाचार्येण प्रणीतं। न्यायवार्तिकतात्पर्यटीकापरिशुद्धिः, न्यायकुसुमाञ्जलिः, एवञ्च आत्मतत्त्वविवेकः इति। एवं जयन्तभट्टः न्यायमञ्जरी इत्येवं रूपेण रचितवान्। न्यायसूत्रमेव अवलम्ब्य सूत्रस्य उपरि एका वृत्तिटीका ज्ञायते। सूत्रस्योपरि या वृत्तिः अस्ति तस्य टीकां सः रचितवान्। तत्कृते न्यायमञ्जरी इत्येवं रूपेण नाम अयच्छत्। तस्य कर्ता तु जयन्तभट्टः, स च एवं रूपेण प्रसिद्धः। तदनन्तरं मध्यकाले भासर्वज्ञः न्यायसारः इत्येवं रूपेण एकं स्वतन्त्रं ग्रन्थं रचितवान्। कः? भासर्वज्ञः। जयन्तभट्टः अपि स्वतन्त्ररूपेण रचनाम् अकरोत्, परन्तु सः तात्पर्यटीकाम् अवलम्ब्य व्यरचयत्। वृत्तिटीकाम् अवलम्ब्य यत् वृत्तिटीका न्यायमञ्जरी इत्येवं रूपेण न्यायसूत्रस्य उपरि एव वृत्तिटीका लिखिता, सा एव न्यायमञ्जरी इत्येवं रूपेण प्रसिद्धा। एवञ्च भासर्वज्ञः न्यायसारः इत्येवं रूपेण ग्रन्थं, स्वतन्त्रं ग्रन्थं रचितवान्। तदनन्तरम् ईश्वरसिद्धिनामकः न्यायकुसुमाञ्जलिः नामकग्रन्थः बौद्धमतखण्डनपरकः प्रसिद्धः। सः कस्य कर्ता? तस्य कर्ता कः? उदयनाचार्यः। पूर्वमेव उक्तं खलु, उदयनाचार्यः सः ईश्वरतत्त्वस्य साधनार्थं तद्ग्रन्थं लिखितवान्। कं ग्रन्थं? न्यायकुसुमाञ्जलिः। तत्र विशिष्टरूपेण ईश्वरतत्त्वनिरूपणवेलायां नास्तिकदर्शनस्य खण्डनम् अकरोत्। ईश्वरं ये न अङ्गीकुर्वन्ति नाम बौद्धाः विशिष्टरूपेण, अतः तत्कालीनः आसीत् सः। अतः बौद्धमतखण्डनपुरस्सरं न्यायकुसुमाञ्जलौ ईश्वरस्य साधनम् अकरोत्। अतः स च ग्रन्थः अत्यन्तं प्रसिद्धः अभवत्। ईश्वरसिद्धिसाधकः बौद्धमतखण्डनपरकः सः ग्रन्थः न्यायकुसुमाञ्जलिः उदयनाचार्यस्य। तदेव वदन्ति न्यायकुसुमाञ्जली इति नामकः प्रसिद्धः। एतत् सर्वं पञ्चमशतकादारभ्य दशमशतकपर्यन्ते कार्यमभूत्। एतत् पञ्चमदशकादारभ्य दशमशतकपर्यन्तेषु समयेषु, परन्तु एकादशशतके अथवा द्वादशशतके काचन न्यायपरम्परा विशिष्टा आरब्धा। सा परम्परा एव द्वादशशतके आरब्धा परम्परा एव नव्यन्यायपरम्परा इत्येवं रूपेण प्रसिद्धा। तावत्पर्यन्तं प्राचीनन्यायः एव।
द्वादशशतकसन्दर्भे न्यायशास्त्र इतिहासे एव एकम् अद्भुतं परिवर्तनमागतं। तस्य परिवर्तनकारः सः गङ्गेशोपाध्यायः। सः किं करोति? न्यायचिन्तामणिः, तत्त्वचिन्तामणिः इत्येवं रूपेण ग्रन्थस्य रचनां करोति। सा रचनाधारा नव्यन्यायधारा इत्युच्यते। द्वादशशतके या नूतना धारा समारब्धा, केचन एकादशशतके इति वदन्ति, केचन द्वादशशतके इति वदन्ति। अस्तु नाम, तच्छतके या आरब्धा नवीना धारा, सा धारा नव्यन्यायधारा, तस्य प्रवर्तकः अयं गङ्गेशोपाध्यायः। सः नूतनम् एकं ग्रन्थधारारूपेण रचनामकरोत्, तदेव तत्त्वचिन्तामणिः इत्येवं रूपेण प्रसिद्धः। तत्त्वचिन्तामणौ प्रमाणमेव विशिष्टरूपेण विवेचनं करोति, तदेव प्रमाणशास्त्रम् इत्युच्यते। एतत् पूर्वं प्रमेयशास्त्रं, प्राचीनन्यायः प्रमेयशास्त्रं, नव्यन्यायः प्रमाणशास्त्रम्। अतः प्रमेयशास्त्रं तु वैशेषिकम् इत्येवं रूपेण उच्यते। प्रमेयं प्रधानं तत्र, तत्तु प्रमेयप्रमाणं प्रधानमासीत्, परन्तु नव्यन्यायधारायां प्रमेयं विहाय केवलं प्रमाणविषयकमेव चिन्तनं कृत्वा प्रमाणधारा एव आरब्धा नूतनरूपेण, सा एव धारा नव्यन्यायधारा। अतः तत्कृते एव प्रमाणशास्त्रम् इत्येवं रूपेण उच्यमानं भवति। नव्यन्यायधारायाः अयमेव मौलिकः ग्रन्थः। कः ग्रन्थः? तत्त्वचिन्तामणिग्रन्थः गङ्गेशोपाध्यायस्य। अस्य ग्रन्थस्य गङ्गेशोपाध्यायस्य पुत्रेण वर्धमानेनापि प्रकाशटीका रचिता। एतस्य ग्रन्थस्य कृते तस्य पुत्रः वर्धमानः प्रकाशटीकां रचितवान्। तादृश तत्त्वचिन्तामणेः एव गदाधरभट्टः अपि एकां टीकां रचितवान्। एवं जगदीशतर्कालङ्कारः अपि टीकां रचितवान्। तदेव जागदीशी टीकापरम्परा, गादाधरी टीकापरम्परा इत्येवं रूपेण प्रसिद्धा भवति। एतत् सर्वं नव्यन्यायपरम्परायाम् आयाति, गङ्गेशोपाध्यायादारभ्य द्वादशशतकादारभ्य। अस्य ग्रन्थस्य टीका गङ्गेशोपाध्यायस्य पुत्रेण वर्धमानेन लिखिता। तदनन्तरं पक्षधरमिश्रेण आलोकटीका लिखिता। पक्षधरमिश्रः आलोकटीकां रचितवान्, तत्कृते एव, तत्त्वचिन्तामणेः एव। यत् वासुदेवमिश्रः न्यायसिद्धान्तसारः इत्येवं रूपेण रचितवान्। रुचिदत्तमिश्रः प्रकाशटीकां रचितवान्। कस्य? न्यायसिद्धान्तसारस्य वा तत्त्वचिन्तामणेः? एतत् रघुनाथः दीधीतिव्याख्यां लिखितवान्, रघुनाथशिरोमणिः। तमेव अवलम्ब्य गदाधरः अपि टीकां रचितवान्, जगदीशः अपि टीकां रचितवान्। तदपि वदति अग्रे। एतत् आलोकचिन्तामणिदीधितिटीकां विलिख्य न्यायशास्त्रस्य विषयबिन्दूनां स्पष्टीकरणं पुनः मथुरानाथतर्कवागीशः सोऽपि अकरोत्। दीधितिकारः अपि वृत्तिं लिखितवान्, एवञ्च दीधितिकारेण सह मथुरानाथः अपि टीकां रचितवान्। एतत् रघुनाथमिश्रेण दीधितिटीका लिखिता, एवमेव मथुरानाथेन अपि तत्र टीका लिखिता। तदनन्तरं जगदीशतर्कभट्टाचार्यः तर्कालङ्कारदीधितेः उपरि टिप्पणीं लिखितवान्। मथुरानाथतर्कवागीशः तत्त्वचिन्तामणिमपि अवलम्ब्य दीधितिमपि अवलम्ब्य सः टीकां रचितवान्। सः जगदीशः, सा टिप्पणी एव जागदीशी इत्येवं रूपेण प्रसिद्धा। एवमेव तत्त्वचिन्तामणिः एवञ्च दीधितिः एतदेव टीकाम् अवलम्ब्य गदाधरभट्टाचार्यः अपि एकां टीकां रचितवान्। सा एव गादाधरी इत्येवं रूपेण अपि प्रसिद्धा। एतदतिरिच्य जगदीशमिश्रः
अनुमानमयूखः यत् वल्लभाचार्यस्य न्यायलीलावती भवदेवस्य न्यायशास्त्रसारः गोवर्धनमिश्रस्य तर्कभाषाप्रकाशः गौरीकान्तसार्वभौमभट्टाचार्यस्य भावार्थदीपिका सद्युक्तिमुक्तावती केशवमिश्रस्य तर्कभाषा अन्नंभट्टस्य तर्कसंग्रहः विश्वनाथपञ्चाननस्य सिद्धान्तमुक्तावती इत्यादि ग्रन्थाः न्यायशास्त्रवाङ्मये प्रसिद्धाः सन्ति। एतदतिरिच्यापि जगदीशमिश्रस्य एते ग्रन्था अनुमानमयूखः न्यायलीलावती न्यायशास्त्रसारः तर्कभाषाप्रकाशः भावार्थदीपिका सद्युक्तिमुक्तावली इत्यादि ग्रन्थाः। एतद्विना तर्कभाषा अपि वर्तते, या वैशेषिकदर्शनमस्ति खलु, तत्र सप्तपदार्थवादः अस्ति, सप्तपदार्थवादस्य आधारेणैव तर्कभाषा लिखिता वर्तते। स च ग्रन्थः अपि भवत्कृते अग्रे पाठ्यग्रन्थरूपेण आगमिष्यति 12 कक्ष्यायाम्। एवं न्यायसिद्धान्तमुक्तावली अपि ग्रन्थः, स च ग्रन्थः भवत्कृते शास्त्रीवर्गे आगच्छति। सोऽपि प्रकरणग्रन्थः एतस्यैव शास्त्रस्य नव्यन्यायशास्त्रस्य। सत्यस्य कर्ता तु विश्वनाथपञ्चाननभट्टाचार्यः इति। एतेषां सर्वेषाम् एका पट्टिका भवत्या आरचनीया, तदानीं स्मृतिपटले स्थापयितुं योग्यरूपेण चिन्तनं कर्तुम् एकं योग्यरूपेण सहयोगः भवति, सारल्यं भवति। एवमेव वैशेषिकग्रन्थानां विषयेपि यद् वैशेषिकसाहित्यं न अतीव विस्तृतमिति प्रतिभाति। नाम न्यायसाहित्यं यथा विस्तृतं तथा वैशेषिकसाहित्यं विस्तृतम् इति न प्रतिभाति। किञ्चित् अल्पाः एव ग्रन्थाः तत्र उपलभ्यन्ते, अतः अधिकाः न सन्ति। अस्य दर्शनस्य आद्यः प्रवर्तकः वैशेषिकसूत्रकारः कः? कणारः महर्षिः। तस्य ग्रन्थः वैशेषिकसूत्रग्रन्थः। तद्ग्रन्थे 10 अध्यायाः भवन्ति, एकैकस्मिन्नपि अध्याये आह्निकद्वयम्, एवञ्च आहत्य 20 आह्निकानि। यत् प्रत्यध्यायम् आह्निकद्वयं सर्वेषु आह्निकेषु इत्याहत्य, नाम 20 आह्निकेषु आहत्य 70-300 सूत्राणि इत्यर्थः। अस्यैव ग्रन्थस्य सूत्राणाम् उपरि रचितं सर्वप्राचीनं भाष्यं तदेव भाष्यं, रावणभाष्यं, यत् इदानीं नोपलभ्यते। पूर्वमेव उक्तं तत्, किन्तु भाष्यमिदम् इदानीं नोपलभ्यते। ब्रह्मसूत्र शाङ्करभाष्यस्य रत्नप्रभटीकायाम् अस्य भाष्यस्य चर्चा समुपलभ्यते। एतस्य भाष्यस्य चर्चा समुपलभ्यते। तदपि शङ्करभाष्ये रत्नप्रभटीकायां, नाम तावत्पर्यन्तं सः ग्रन्थः आसीत् इति ज्ञायते। शङ्कराचार्याणां कालेपि आसीत्, तदनन्तरिकरत्नप्रभटीकाकारः तत्कालेपि आसीत्। तदनन्तरं स च ग्रन्थः कुत्रापि लुप्तः जातः, न उपलभ्यमानः वर्तते इति ज्ञायते। अन्यथा तद्ग्रन्थे एतस्य उल्लेखः न भवेत् खलु। टीकायाः उल्लेखः इति चेत् रत्नप्रभटीकायां चर्चा एव वर्तते, एतद्ग्रन्थविषयकविषयाणां चर्चा एव वर्तते इति चेत् ग्रन्थोपलब्धिः आसीत् इत्येव अर्थः। वैशेषिकसूत्राणाम् उपरि समुपलब्धेषु भाष्येषु इदानीं प्रशस्तभाष्यभाष्यं यद्वर्तते पूर्णरूपेण उपलभ्यते, सर्वाङ्गपूर्णं वर्तते। नाम एतत् प्रशस्तपादभाष्यं विना अन्यद् भाष्यादिकं किञ्चित् उपलभ्यते, परन्तु पूर्णरूपेण नास्ति। सर्वाङ्गपूर्णं भाष्यम् इति चेत् प्रशस्तपादभाष्यं। यथा न्यायसूत्रस्य सूत्राणां भाष्यं वात्स्यायनभाष्यं, तथा वैशेषिकसूत्राणां भाष्यं प्रशस्तपादभाष्यं। प्रशस्तपादः इति तस्य ऋषेः नाम, यत् सः भाष्यकारः। वैशेषिकसिद्धान्तानां स्पष्टतया विचारः अस्मिन् ग्रन्थे द्रष्टुं शक्यते। कस्मिन् ग्रन्थे? प्रशस्तपादभाष्यग्रन्थे। अस्य ग्रन्थस्य अपरं नाम
पदार्थधर्मसङ्ग्रहः पदार्थानां यः धर्मः तस्य स्वरूपं तस्य सङ्ग्रहः तत्र कृतः अस्य पदार्थस्य अयं धर्मः तस्य पदार्थस्य अयं धर्मः इत्येवं रूपेण विशिष्य सप्तानामपि पदार्थानां षण्णामपि पदार्थानाम् एकस्य अभावपदार्थस्य इति सर्वेषाञ्च धर्माः तत्र सङ्गृहीताः अतः पदार्थधर्मसङ्ग्रहः इत्यपि एतस्य भाष्यस्य प्रशस्तपादभाष्यस्य अपरं नाम यत् केचन पदार्थधर्मसङ्ग्रहः इति प्रशस्तपादस्य स्वतन्त्रः ग्रन्थः अपि अस्ति इत्येवं रूपेण स्वीकुर्वन्ति प्रशस्तपादभाष्यस्यैव एवं नाम नास्ति तस्य ये अपरः ग्रन्थः एव एवं रूपेण वर्तते स्वतन्त्रग्रन्थः इत्यपि केचन स्वीकुर्वन्ति परन्तु न उपलभ्यते इति कृत्वा इममेव पदार्थधर्मसङ्ग्रहः इत्येवं रूपेण अन्ये वदन्ति इत्यर्थः अस्य ग्रन्थस्य उपरि चतस्रः टीकाः उपलभ्यन्ते यथा दाक्षिणात्यस्य व्योमशिवाचार्यस्य किरणावली अस्य ग्रन्थस्य नाम भाष्यस्य प्रशस्तपादभाष्यस्य उपरि टीकाः अपि लभ्यन्ते चतस्रः टीकाः तत्र किरणावली टीका प्रसिद्धा व्योमवती व्योमाचार्येण लिखितं तथा दर्शयन्ति ज्ञायते व्योमशिवाचार्यस्य किरणावली टीका ज्ञायते वङ्गवास्तव्यस्य श्रीधराचार्यस्य न्यायकन्दली टीका अपि लभ्यते श्रीवत्सस्य लीलावती टीका एतासु टीकासु किरणावली सर्वप्रसिद्धा टीका वर्तते अत्र चतस्रः टीकाः समुपलभ्यन्ते इत्युक्तं तिस्रः एव टीकाः अत्र दर्शिताः एका किरणावली द्वितीया न्यायकन्दली अपरा लीलावती इत्येवं रूपेण अपरमस्ति खलु ईशवीयद्वादशशतके वल्लभाचार्यः मूलवैशेषिकसूत्राणामुपरि न्यायलीलावती इत्येवं रूपेणापि टीकां रचितवान् ग्रन्थं लिलेख लीलावती न्यायलीलावती एवञ्च किमभूत् किरणावली न्यायकन्दली लीलावती न्यायलीलावती यत् किरणावली व्योमशिवाचार्यस्य न्यायकन्दली श्रीधराचार्यस्य लीलावती श्रीवत्सस्य एवञ्च न्यायलीलावती वल्लभाचार्यस्य इत्येवं रूपेण ज्ञायते अस्य ग्रन्थस्योपरि मिथिलासु व्याख्यासु गङ्गेशोपाध्यायस्य पुत्रस्य वर्धमानस्य प्रकाशव्याख्या शङ्करमिश्रस्य कण्ठाभरणव्याख्या रघुनाथशिरोमणेः दीधिव्याख्या च प्रसिद्धा नाम न्यायलीलावती अस्ति खलु तन्न्यायलीलावत्याः उपरि तिस्रः व्याख्याः प्रसिद्धाः वर्तन्ते गङ्गेशोपाध्यायः अपि एकां व्याख्यां गङ्गेशोपाध्यायस्य पुत्रः वर्तमानः यः वर्धमानः तत्रापि गङ्गेशोपाध्यायस्य प्रकाशटीकां लिखितवान् सः अत्रापि एकां प्रकाशव्याख्यां लिखति शङ्करमिश्रः कण्ठाभरणव्याख्यां लिखति रघुनाथशिरोमणिः दीधिव्याख्यां लिखति दीधिव्याख्या एवं दीधिव्याख्या तत्रापि आसीत् नाम तत्रैव तत्त्वचिन्तामणेः दीधिव्याख्या आसीत् दीधिटीका इत्यासीत् अत्रापि न्यायलीलावत्याः अपि उपरि यशः दीधिव्याख्यां लिखति ग्रन्थद्वयं वर्तते दीधिः सः यां टीकां लिखति तत्कृते दीधितिः इत्येव नाम आयच्छति दीधितिः नाम प्रकाशः किरणं दीधितिः सूर्यस्य दीधितिः किरणम् इत्यर्थः नाम प्रकाशः तस्य ग्रन्थस्य व्याख्यया अहं प्रकाशं करोमि इत्यर्थः एवं यथा करदीपेन अन्धकारस्य स्थानं प्रकाशयति तथा अत्र निगूढरूपेण प्रतिपादितस्य अर्थतत्त्वस्य दीधितिव्याख्यया प्रकाशं करोति इत्यर्थः ईशवीयशतके पञ्चमशतके पुनः वैशेषिकसूत्राणामुपरि सूत्राणामुपरि शङ्करमिश्रस्य प्रौढटीका अपि प्रसिद्धा अस्ति शङ्करमिश्रस्य अपरापि प्रौढा टीका अपि वर्तते तत्र
मिथिलायाः सुप्रसिद्धः विद्वान् भवनाथः तस्य पुत्रः शङ्करमिश्रः कणादसूत्राणाम् उपरि यां टीकां लिखितवान् तत्कृते उपस्कारः इति नाम शङ्करमिश्रस्य उपस्कारः इति एका टीकापि प्रसिद्धा वर्तते। तदतिरिच्य वङ्गदेशस्य जयनारायणभट्टाचार्येण विवृतिः इत्येवं रूपेणापि टीका रचिता। तदपि वैशेषिकसूत्रमेव आधारीकृत्य चन्द्रकान्तभट्टाचार्येण तस्य भाष्यमपि एकं रचितं। चन्द्रकान्तभट्टाचार्यस्य भाष्यं तु नवीनं, तत्पूर्वं तु प्रशस्तपादभाष्यमासीत्। बह्व्यः व्याख्याः टीकाः अनुवादग्रन्थाः श्लोकाः अधुनापि अनेकैः लिख्यन्ते। अधुनापि अनेके एतस्य सूत्रस्य उपरि व्याख्यादिकं वृत्त्यादिकं एवञ्च टीकादिकं स्वकीय अभिप्रायादि प्रदर्शनपुरस्सरं लिखन्त्येव इत्यर्थः। एवम् अनवरुद्धतया नाम अवरोधाय एव नाभूत्, स्थगितमेव नाभूत्, कण्टिन्यूयस्लि इत्यर्थः, सततरूपेण इत्यर्थः। अनवरुद्धतया सततम् अस्य साहित्यं परिवर्धितं नाम न्यायशास्त्रस्य एवञ्च वैशेषिकशास्त्रस्य न्यायदर्शनस्य एवं वैशेषिकदर्शनस्य च साहित्यम् इत्याकारकं परिवर्धितम् इति ज्ञायते इति अवलोक्यते। एवं रूपेण एतद्दर्शनस्य ग्रन्थपरम्परापि प्रसिद्धा इत्येवं रूपेण अस्माभिः अवगन्तुं शक्यते। अग्रे च अस्य ग्रन्थस्य स्वाध्यायः, अस्य पाठस्य स्वाध्यायादिकं परिपूर्य श्वः प्रदर्शयति। श्वः प्रथमपाठस्यापि स्वाध्यायं सम्पूर्णरूपेण उक्त्वा भवत्या अत्रैव प्रदर्शनीयम्, उपपादनीयं। तत्तु तव कर्तव्यं तदपि अत्र अहं रेकार्ड् करोमि, तेन त्वया पठितम् इति तु ज्ञायते अतः। ओके, राधे कृष्ण, जय श्रीमन्नारायण, जय श्री स्वामिनारायण, श्रीमते रामानुजाय नमः।